शिष्टपृच्छुचिः सिद्धार्थशितु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नरः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिवृद्धिवावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रयुनन्तयुध इष्टो विशिष्टशिष्टेश्च शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रथितप्राणप्राणदो वासवानुजः अपान्विधिरधिष्ठानमप्रमत्तप्रतिष्ठितः स्कन्दस्कन्दधरो धूर्यो अशोकस्तारणस्तारः शूरशौरिर्गणेश्वरः अनुकूलशतावर्तपद्मीपद्मनिवेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भशरीरवृतः महर्धिरुद्धोरुद्धात्मा महाक्षो गरुडध्वजः अतुलश्चरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणरक्षण्यो लक्ष्मीवान् समितिज्ञयः निक्षरो रोहितो मार्गो हेतुर्दामोदरः सः प्रणवक्रतुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुपदोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणो प्रमाणम् बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूर्धर्मयोगो महामखः नक्षत्रनिर्नक्षत्रे क्षमक्षामः समीहनः यज्ञयुज्यो महेजश्च क्रतुसत्रम् सताम् गतिः सर्वदर्शी भूत्वा